ओम काल कालाय विद्महे कालाधीताय धीमहि तन्नकाल भैरव प्रचोदयात्। ओम नमो भगवते रुद्रायाम नमस्ते रुद्रमण्डप प्रतोदीशवे नमः नमस्ते अस्तु धन्महे स्वपुत्रान पदे नमः यादगिरः शिवतमाधिपं भूमते तनः शिवाटरव्याजातपदजानोः वृद्धमृडया व्याधेरुद्धिबाधनोरघोरापः पकाशिनी सजानस्तनुभाषन्दमया गिरिजन्ध विजादशीः यामिषं गिरिजन्दहस्ते प्रभश्यस्तवे शिवाङ्गिरत्रतां कुरुमाहि पुंषे पुरुषं जगत् शिवेन वदथा सुवा गिरिसाच्च वधामसि यथा निःशर्वमित्यगतयक्ष्मकम् सुमनासथे अध्यबोदतधिभक्ताः प्रथमो दैव्योऽभिषेके अहीकश्च सर्वाहञ्जम् भजन् सर्वाश्च यादुधान्यः असव्यस्थाम् ब्रोहर्णबुदबभ्रोः शुमङ्गलः एते मागम् रुद्रा अभिधो दिक्षः श्रुताः सहस्र सोवैशाकम् हेडजीमहे असव्यावसर्पथि नीलग्रीवो विलोहितः उदैनम् गोपादृशन्न पृशन् उदहार्यः उदैनम् विश्व भूतानि सदृष्ट मृढजाधिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीरुषेः अधोजेहस्य तत्त्वानोऽहम् तेभ्यो करन्नमः प्रमुञ्झधन्वरस्त्वमुपज राज्ञोर्ध्याम् यास्थेहस्तैषवः परहधापगभोवप अवदध्यतनुस्तवम् सहस्राक्ष शतेषुतेर्यशल्यानाम् मुखा शिवो नः सुमनः भव विद्यन्दनत्वभर्धिनो विशल्यो भानभागुम् हुताम् अनेशन्नशेटव आभुरस्य निषङ्गतिः यादेहे तर्मे नुष्ठमे हस्ते बभूवते तनुः त्वयात्मान् विश्वधस्तुपयक्ष्मय परिभुज नमस्ते हस्ताजुधाय अनादधाय कृष्णवेः उपाभ्याम् उदधे नमो बाहुभ्याम् समदन्वनेः परिधेदन्वनो हेति रत्वान् प्रणक्तविश्वतः अथो जैडचक्रवारेहस्मिन् निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महाधीवाय स्वयम्भगाय त्रिपुरान्धकाय त्रिखाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वरागणधाधिपाय श्रीमन्महाधीवाय नमः नमो हिरण्यभाहवे शेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पथाये नमो नमः सस्पिन्धराय ऋषिमदेवतीनाम् पथाये नमो नमो बभ्रजाय विभ्राजिनेन्द्राणाम् पथाये नमो नमो हरिकेशायोग वीधिने पुष्ठानाम् पथाये नमो नमो भवद्गहेत्ये पथये नमो नमो रुद्रायादधारिणे क्षेत्राणाम् पथये नमो नमः सूतायाहन्त्याय वनानाम् पथये नमो नमो रोहिताय पथये वृक्षाणाम् पथये नमो नमो मन्त्रिणे वानिधाय कक्षाणाम् पथये नमो नमो भुवन्तये वारिवत्कृथायौषधीनाम् पथये नमो नमः वृक्षैर्घोषाय क्रन्दगते वृक्षीणाम् पथये नमो नमः कृष्णभीताय धावते सत्वनाम् पथये नमः नमस्तहमानाय निभ्याधिन आभ्याधिनीनाम् पथये नमो नमः कृभाय निषङ्गिणेः सेनानाम्
गन्धर्वभ्यः प्रकृन्तानां पतये नमो नम वृष्णीशने गिरिधराय कुलुञ्चानां पतये नमो नम युषमभ्य धन्वाविभ्यश्च वो नमो नम आधन्वानेभ्यः प्रतिशधानेभ्यश्च वो नमो नम आयस्तभ्य विसृतृभ्यश्च वो नमो नमोऽस्तुभ्य ऋभ्यस्य वो नमो नमः शीनेभ्यस्य वो नमो नमस्तुभ्यो व्याघ्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावभ्यश्च वो नमो नमः शभाभ्यः शभावदिभ्यश्च वो नमो नमः श्वेभ्यो अश्वपदिभ्यश्च वो नमः नम आभ्यादिनेभ्यो विध्यन्धेभ्यश्च वो नमो नमोघनाभ्यः त्रिगुम्भदेभ्यश्च वो नमो नमो वृक्षेभ्य कृत्सपदिभ्यश्च वो नमो नमो व्राधेभ्यो व्राधपदिभ्यश्च वो नमो नमो घणेभ्यो घणपदिभ्यश्च वो नमो नमो विरूपेभ्य विश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो ऋतुभ्य रथेभ्यश्च वो नमो नमो रथेभ्यो रथपदिभ्यश्च वो नमो नमः श्येनाहभ्यश्येनानिभ्यश्च वो नमो नमः क्षत्रभ्यस्तङ्क्रहीभ्यश्च वो नमो नमः सक्षभ्यो रथधारेभ्यश्च वो नमो नमः कुलालेभ्य कर्मारेहेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो विषादेभ्यश्च वो नमो नम इषिगृभ्यो धन्वगृभ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वभदिभ्यश्च वो नमः नमो भवागज रुद्रागज नमः शर्वागज पशुपतजे जनमो नीलग्रीवागज दिधिघण्ठागज नमस्तवर्धिने च व्युक्तकेशागज नमस्सहस्राक्षागज शतधन्वने जनमो गिरिजागत विभिष्ठागज नमो मेरुष्ठमायजेषु मदे जनमोः ह्रस्वागज वामनागज नमो बृहदेशीगतेजनमो वृद्धागज संवृद्धने जनमो अग्रिगागज प्रथमागज नम आशभेदागजिरागज नम शीघ्र्यागज शीभ्यागज नम ऊर्म्यागज अस्वन्यागज नम स्रोदस्यागज दीप्यागज।